विजयताम् शैलाधिप एव दैवदन्नः प्रजभाद्रेश्वर एव दैवदन्नः शैलाधिप एव दैवदन्नः भगवान् वेङ्कट एव दैवदन्नः श्री श्रीनिवासः परदैवदन्नः श्री श्रीनिवासः परमन्धनन्नः श्री श्रीनिवासः कुलदैवदन्नः श्रीधर्मः भद्राद्ये भाग्यलक्ष्मीः करतलकमले सर्वदा दानलक्ष्मीः दोर्दण्डे वीरलक्ष्मीः हृदयसरसिजे भूतकारुण्यलक्ष्मीः भट्टाग्रे शौर्यलक्ष्मीः निखिलगुणलक्ष्मीः सर्वाङ्गे सौम्यलक्ष्मीः वयतु विजयताम् सर्वलक्ष्मीः श्रीर्वर्चस्वमायुष्यमारोग्यमावीधात् शोभामानम् महीयते धान्यम् धनुर्धरायुः कान्ताय कल्याणनिधये श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम् लक्ष्मीप्रसन्न वेङ्कटेश्वरभ्यस्तु। you